नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे सर्वेषां स्वागतम्। पूर्वतन पाठे वयं स्म इत्यस्य विषये अभ्यासं कृतवन्तः। गच्छति स्म, पठति स्म, लिखति स्म, अहं मार्गे गच्छामि स्म, एकः सर्पः आगतः, अहं लिखामि स्म, मम सखी आगतवती, एतादृश अन्य उदाहरणानि वदन्ति वा? के वदन्ति? हस्तम् उपरि कुर्वन्तु। भवती वदतु। मन्दिरे पूजा प्रचलति स्म। उत्तमम्। बकासुरः सम्यक् खादति स्म। उत्तमम्। ह्यः अहं चित्रमन्दिरे चित्रं पश्यामि स्म। उत्तमम्। क्रीडाङ्गणे बालाः सर्वे क्रीडन्ति स्म। गतदिने अहं ग्रन्थालये पठामि स्म। ह्यः अहम् उपाहारगृहे भोजनं करोमि स्म। उत्तमम्। कुम्भकर्णः सम्यक् निद्रां करोति स्म। भवान् वदति वा? हा। मम पिता वित्तकोषे कार्यं करोति स्म। अन्यवान् भवान् वदतु। विवेकानन्दः सम्यक् भाषणं करोति स्म। उत्तमम्। बाल्ये अहम् अधिकं क्रीडामि स्म। बाल्ये मम अनुजा अधिकं रोदनं करोति स्म। रावणः अधिकं युद्धं करोति स्म। उत्तमम्। शकुनी वञ्चनं करोति स्म। समीचीनम्। अहम् एकवचने वाक्यं वदामि, भवन्तः बहुवचने परिवर्तयन्तु। यथा बालकः गच्छति स्म, बालकाः गच्छन्ति स्म, बालकः गच्छति स्म, बालकाः गच्छन्ति स्म, छात्रः पठति स्म, छात्राः पठन्ति स्म, गायकः गायति स्म, गायकाः गायन्ति स्म, सेवकः कार्यं करोति स्म, सेवकाः कार्यं कुर्वन्ति स्म, शिक्षकः पाठयति स्म, शिक्षकाः पाठयन्ति स्म, अहं लिखामि स्म, वयं लिखामः स्म। पुनः वदन्तु। वयं लिखामः स्म। अहं श्लोकं वदामि स्म, वयं श्लोकं वदामः स्म, अहं हसामि स्म, वयं हसामः स्म, अहं उपविशामि स्म, वयं उपविशामः स्म, अहं खादामि स्म, वयं खादामः स्म, अहं पश्यामि स्म, वयं पश्यामः स्म। उत्तमम्। सुधाखण्डः अस्ति, सुधाखण्डः अस्ति, सुधाखण्डः भग्नः अभवत्, सुधाखण्डः भग्नः अभवत्, अभवत्। हस्ते किम् अभवत्? क्षतः अभवत्, क्षतः अभवत्। श्रीविद्यायाः हस्ते क्षतः अभवत्। भवत्याः स्नानम् अभवत् वा? आम्, मम स्नानम् अभवत्। भवत्याः भोजनम् अभवत् वा? आम्, मम भोजनम् अभवत्। भवत्याः पूजा अभवत् वा? आम्, मम पूजा अभवत्। भवत्याः जन्मदिनम् अभवत् वा? मम जन्मदिनं न अभवत्। अभवत्। भवतः परीक्षा अभवत् वा? न, मम परीक्षा न अभवत्। भवतः पठनम् अभवत् वा? आम्, मम पठनम् अभवत्। भवतः लेखनम् अभवत् वा? आम्, मम लेखनम् अभवत्। भवतः विवाहः अभवत् वा? न, मम विवाहः न अभवत्। भवतः निद्रा अभवत् वा? आम्, मम निद्रा अभवत्। समीचीनम्। इदानीम् अभवत् इति शब्दम् उपयुज्य वाक्यानि वदन्तु। वदन्ति वा? राज्यं सभा न अभवत् इति वदतु। स्वातन्त्र्यदिनाचरणम् अभवत्। भारतदेशः स्वतन्त्रम् अभवत्। स्वतन्त्रः अभवत्। पुनः वदतु। भारतदेशः स्वतन्त्रः अभवत्। उत्तमम्।
मम अनुजस्य जन्मदिनं न अभवत्। दसरा उत्सवः अभवत्। मम विद्यालये वार्षिकोत्सवः अभवत्। उत्तमम्। यः मार्गे अपघातम् अभवत्। अपघातः अभवत्। पुनः वदतु। यः मार्गे अपघातः अभवत्। उत्तमम्। भारते प्लासीकरणः अभवत्। उत्तमम्। रक्षाबन्धन उत्सवः अभवत्। उत्तमम्। इदानीम् अहं वर्तमानकाले वाक्यं वदामि, भूतकाले परिवर्तनं कुर्वन्तु। यथा कार्यक्रमः भवति, कार्यक्रमः अभवत्। कार्यक्रमः भवति, कार्यक्रमः अभवत्। शिरोवेदना भवति, शिरोवेदना अभवत्। तस्य ज्ञानोदयः भवति, तस्य ज्ञानोदयः अभवत्। मम आनन्दः भवति, मम आनन्दः अभवत्। तस्याः दुःखं भवति, तस्याः दुःखम् अभवत्। तस्य पश्चात्तापः भवति, तस्य पश्चात्तापः अभवत्। वयम् इदानीम् एकं नूतनशब्दयोजन अभ्यासं कुर्मः। विष्णुदेव उत्तिष्ठतु, कृपया आगच्छतु, किञ्चित् गृह्णातु। सः मम पुस्तकं पठितवान्। वदन्तु। सः मम पुस्तकं पठितवान्। अर्थः अभवत् वा? सः मम पुस्तकं पठितवान्। इदानीं सः इति शब्दस्य स्थाने, एतत् स्थाने अन्यशब्दस्य प्रयोगः करणीयः। उदाहरणार्थं गणेशः मम पुस्तकं पठितवान्। सः स्थाने अन्यशब्दस्य प्रयोगः करणीयः। वदन्ति वा? गणेशः मम पुस्तकं पठितवान्। अन्य उदाहरणं वदतु। नरेन्द्रः मम पुस्तकं पठितवान्। उत्तमम्। शङ्करः मम पुस्तकं पठितवान्। विनोदः मम पुस्तकं पठितवान्। गोपालः मम पुस्तकं पठितवान्। गिरीशः मम पुस्तकं पठितवान्। महेशः मम पुस्तकं पठितवान्। उत्तमम्। भवान् वदतु। रामः मम पुस्तकं पठितवान्। कृष्णः मम पुस्तकं पठितवान्। उत्तमम्। रमेशः मम पुस्तकं पठितवान्। भवान् वदतु। गिरीशः मम पुस्तकं पठितवान्। भवान् वदतु। श्रीकृष्णः मम पुस्तकं पठितवान्। कृष्णः, श्रीकृष्णः। उत्तमम्। इदानीं मम इति शब्दस्य स्थाने अन्यशब्दः योजनीयः। उदाहरणार्थं सः भवतः पुस्तकं पठितवान्, सः गिरीशस्य पुस्तकं पठितवान्। वदन्ति वा? वदतु। सः अक्षयस्य पुस्तकं पठितवान्। उत्तमम्। सः श्राव्यस्य पुस्तकं पठितवान्। श्राव्यायाः। सः श्राव्यायाः पुस्तकं पठितवान्। उत्तमम्। सः गिरीशस्य पुस्तकं पठितवान्। सः कस्य पुस्तकं पठितवान्? उत्तमम्। सः तव पुस्तकं पठितवान्। सः धन्यायाः पुस्तकं पठितवान्। सः सहनायाः पुस्तकं पठितवान्। सः तस्य पुस्तकं पठितवान्। उत्तमम्। सः रामस्य पुस्तकं पठितवान्। उत्तमम्। सः विवेकस्य पुस्तकं पठितवान्। उत्तमम्। सः कृष्णस्य पुस्तकं पठितवान्। सः अच्युतस्य पुस्तकं पठितवान्। सः एतस्य पुस्तकं पठितवान्। उत्तमम्। सः अध्यापकस्य पुस्तकं पठितवान्। सः कृष्णस्य पुस्तकं पठितवान्। उत्तमम्। इदानीं पुस्तकस्थाने अन्यशब्दं वदन्तु। उदाहरणार्थं सः मम कथां पठितवान्। सः मम कथां पठितवान्। पुस्तकस्थाने अन्यशब्दः योजनीयः। वदन्ति वा? भवान् वदतु। सः मम ग्रन्थं पठितवान्। उत्तमम्। सः मम उत्तरं पठितवान्। सः मम पद्यं पठितवान्। उत्तमम्। सः मम कादम्बरीं पठितवान्। सः मम उपन्यासं पठितवान्। सः
सः मम टिप्पणीं पठितवान् तमं सः मम प्रश्नान् पठितवान् प्रश्नं पठितवान् प्रश्नं पठितवान् भवती वदतु सः मम गद्यं पठितवान् सः मम कथां पठितवान् सः मम काव्यं पठितवान् सः मम ग्रन्थं पठितवान् सः मम लेखं पठितवान् भवती वदतु सः मम गद्यं पठितवान् गद्यं मम पत्रिकां पठितवान् इत्यादिकम् सः मम कवनं पठितवान् उत्तमं सः मम दिनचरीं पठितवान् उत्तमं सः मम कवितां पठितवान् उत्तमम् इदानीं पठितवान् इति स्थाने अन्यशब्दं वदन्तु था सः मम पुस्तकं लिखितवान् भवान् वदति सः मम पुस्तकं दत्तवान् उत्तमं सः मम पुस्तकं चोरितवान् उत्तमं सः मम पुस्तकं नीतवान् उत्तमं सः मम पुस्तकं दृष्टवान् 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 उत्तमं हा सः मम पुस्तकं लेखितवान् लिखितवान् लिखितवान् अस्तु सः मम पुस्तकं स्थापितवान् ओ सः मम पुस्तकं गृहीतवान् उत्तमं सः मम पुस्तकं पाठितवान् सः मम पुस्तकं प्रेषितवान् उत्तमं हा सः मम पुस्तकं नाशितवान् ओ सः मम पुस्तकं खादितवान् छात्रः ग्रन्थालयं गच्छति पुस्तकं पठति छात्रः ग्रन्थालयं गत्वा पुस्तकं पठति पुस्तकं पठति निद्रां करोति पुस्तकं पठित्वा निद्रां करोति स्नानं करोति पूजां करोति स्नानं कृत्वा पूजां करोति श्लोकं वदति क्षीरं पिबति श्लोकं उक्त्वा क्षीरं पिबति गच्छति गत्वा पठति पठित्वा लिखति लिखित्वा छात्रः विद्यालयं गच्छति छात्रः विद्यालयं गच्छति अनन्तरं पाठं पठति अत्र वाक्यद्वयमस्ति छात्रः विद्यालयं गच्छति अनन्तरं पाठं पठति एकवाक्यं कुर्मः छात्रः विद्यालयं गच्छति गत्वा छात्रः विद्यालयं गत्वा पाठं पठति पुस्तकं पठति गृहपाठं लिखति पुस्तकं पठित्वा गृहपाठं लिखति गच्छति गत्वा पठति पठित्वा लिखति लिखित्वा खादति खादित्वा क्रीडति क्रीडित्वा पतति पठित्वा वदति उक्त्वा करोति कृत्वा शृणोति श्रुत्वा उत्तमम् अहम् इदानीं वाक्यद्वयं वदामि योजयित्वा एकवाक्यं वदन्तु उदाहरणार्थं बालकः गृहपाठं लिखति निद्रां करोति गृहपाठं लिखित्वा निद्रां करोति वदन्तु बालकः गृहपाठं लिखित्वा निद्रां करोति सत्यं वदति महापुरुषः भवति सत्यं उक्त्वा महापुरुषः भवति मन्दिरं गच्छति देवं नमति मन्दिरं गत्वा देवं नमति स्नानं करोति पूजां करोति स्नानं कृत्वा पूजां करोति दुर्गुणं त्यजति सज्जनः भवति दुर्गुणं त्यजित्वा
त्यक्त्वा त्यजति त्यक्त्वा दुर्गुणं त्यक्त्वा सज्जनः भवति इदानीं गत्वा पठित्वा लिखित्वा एतादृश शब्दान् उपयुज्य वाक्यानि वदन्तु अहं दूरदर्शनं दृष्ट्वा क्षीरं पिबामि उत्तमम् अहं चलनचित्रं दृष्ट्वा नृत्यामि भवान् वदतु काकः नदीं गत्वा जलं पिबति अहं विद्यालयं गत्वा पाठं पठामि अहम् इदानीम् एकां कथां वदामि श्रद्धापूर्वकं शृण्वन्तु एकः भिक्षुकः अस्ति भिक्षुकः प्रतिदिनं भिक्षाटनं करोति प्रतिगृहं गच्छति भवती भिक्षां देहि इति वदति गृहिणी भिक्षां ददाति भिक्षारूपेण किं किं ददाति अन्नं ददाति धनं ददाति पुरातनवस्त्रं ददाति भिक्षुकः भिक्षां स्वीकरोति आहारः अस्ति अन्नमस्ति भिक्षुकः खादति वस्त्रमस्ति धरति भिक्षुकस्य गृहं नास्ति भिक्षुकः धर्मशालायां वासं करोति भिक्षाटन अनन्तरं भिक्षुकः धर्मशालां गच्छति भिक्षुकस्य समीपे एकं ताम्रपात्रम् अस्ति भिक्षाटनानन्तरं धनमस्ति भिक्षुकः किं करोति ताम्रपात्रे स्थापयति आहारं खादति धनं ताम्रपात्रे स्थापयति किञ्चित् कालानन्तरं एतत् ताम्रपात्रं पूर्णं भवति तदा भिक्षुकः विचारं करोति बहु धनमस्ति किं करोमि इति सः चिन्तयति अहं काशीनगरं गच्छामि विश्वनाथस्य दर्शनं करोमि काशीनगरे विश्वनाथः अस्ति विश्वनाथस्य दर्शनं करोमि पुण्यं सम्पादयामि इति भिक्षुकः चिन्तयति भिक्षुकः ताम्रपात्रं स्वीकृत्य काशीनगरं गच्छति ताम्रपात्रमस्ति स्यूते ताम्रपात्रमस्ति ताम्रपात्रं स्वीकृत्य भिक्षुकः काशीनगरं गच्छति काशीनगरे एका नदी अस्ति का नदी जानन्ति काशीनगरे गङ्गानदी अस्ति प्रवासकारणतः भिक्षुकस्य शरीरं मलिनम् अस्ति भिक्षुकः चिन्तयति अहं प्रथमं स्नानं करोमि अनन्तरं देवदर्शनं करोमि इति भिक्षुकः चिन्तयति किन्तु स्यूते ताम्रपात्रमस्ति स्नानसमये भिक्षुकः ताम्रपात्रं कुत्र स्थापयति यदि नदीतीरे स्थापयति चोराः नयन्ति अन्यस्य हस्ते ददाति परिचयः नास्ति विश्वासः नास्ति भिक्षुकः बहु विचारं करोति नदीतीरे सर्वत्र सिकताः सन्ति सिकताः भिक्षुकः सिकतासु एकं गर्तं करोति तत्र ताम्रपात्रं स्थापयति उपरि सिकतां प्रसारयति पुनः चिन्तयति स्नानानन्तरम् अहं कथं जानामि ताम्रपात्रं कुत्र अस्ति इति सिकतानां वर्णः सर्वत्र समानवर्णः पुनः चिन्तयति एकम् उपायं करोति सिकताभिः सः एकं शिवलिङ्गं करोति सिकताभिः एकं शिवलिङ्गं करोति नमस्कारं करोति पूजां करोति नमस्कारं करोति निश्चिन्ततया स्नानार्थं गच्छति चिन्ता नास्ति शिवलिङ्गमस्ति अधः ताम्रपात्रमस्ति इति भिक्षुकः चिन्तयति किञ्चित् कालानन्तरं तत्र अन्य एक यात्रिकः आगच्छति अनेकयात्रिकः आगच्छति सः पश्यति
नदी तीरे एकं शिवलिंगम् अस्ति। नद्यां एकः स्नानं करोति। सः यात्रिकः चिन्तयति, अहो काशीनगरे एका पद्धतिः अस्ति। प्रथमं शिवलिङ्गनिर्माणम्, अनन्तरं गङ्गास्नानम् इति यात्रिकः चिन्तयति। सः अपि एकं शिवलिङ्गं करोति, स्नानार्थं गच्छति। बहु जनाः आगच्छन्ति, सर्वेपि एकैकं शिवलिङ्गं कुर्वन्ति, स्नानार्थं गच्छन्ति। पश्यन्तु, जनाः अत्र शिवलिङ्गं कुर्वन्ति, स्नानार्थं गच्छन्ति। किञ्चित् कालानन्तरं भिक्षुकस्य स्नानं समाप्तं भवति। भिक्षुकः नदीतीरम् आगच्छति, पश्यति सर्वत्र शिवलिङ्गानि, अत्र पश्यति शिवलिङ्गं, तत्र पश्यति शिवलिङ्गं, सर्वत्र शिवलिङ्गानि सन्ति। भिक्षुकः स्वेन कृतं शिवलिङ्गं ज्ञातुं न शक्नोति, तस्य ताम्रपात्रं नष्टं भवति। तदा भिक्षुकः कारणं चिन्तयति। भिक्षुकः बहु बुद्धिमान् अस्ति, सः कारणं चिन्तयति। लोकः गतानुगतिकः अस्ति, एकः गच्छति, अन्यः अनुसरणं करोति, कारणं न चिन्तयति। तद् कारणतः मम ताम्रपात्रं नष्टम् अभवत् इति भिक्षुकः चिन्तयति। एकं श्लोकं वदति, गतानुगतिको लोकः न लोकः पारमार्थिकः, गङ्गासैकतलिङ्गेन नष्टं मे ताम्रभाजनम् इति वदति। कथायाः अर्थं ज्ञातवन्तः वा? आम् ज्ञातवन्तः। धन्यवादः। नमो नमः। नमो नमः। नमो नमः। नमो नमः। संस्कृतभाषाशिक्षणे भवतां हार्दं स्वागतम्। वयं सम्भाषणस्य अभ्यासं कुर्मः। पूर्वतनपाठे त्वा इत्यस्य अभ्यासं कृतवन्तः, तस्य पुनःस्मरणं कुर्मः। अहं वाक्यद्वयं वदामि, भवन्तः एकं वाक्यं कुर्वन्तु। उदाहरणार्थं, बालकः शालां गच्छति, पुस्तकं पठति। बालकः शालां गत्वा पुस्तकं पठति। ज्ञातं वा? ज्ञातम्। सः भजनं करोति, भोजनं करोति। सः भजनं कृत्वा भोजनं करोति। सज्जनः श्लोकं पठति, आहारं स्वीकरोति। सज्जनः श्लोकं पठित्वा आहारं स्वीकरोति। अहं फलं खादितवान्, जलं पीतवान्। अहं फलं खादित्वा जलं पीतवान्। सा पत्रं लिखितवती, प्रेषितवती। सा पत्रं लिखित्वा प्रेषितवती। भवान् धनं ददातु, पुस्तकं नयतु। भवान् धनं दत्त्वा पुस्तकं नयतु। वयं पठामः, लिखामः। वयं पठित्वा लिखामः। सः स्नानं करोति, भोजनं करोति। सः स्नानं कृत्वा भोजनं करोति। सः धनं ददाति, पुस्तकं स्वीकरोति। सः धनं दत्त्वा पुस्तकं स्वीकरोति। सः क्रीडति, पठति। सः क्रीडित्वा पठति। सः श्लोकं वदति, उपविशति। सः श्लोकं भूत्वा उपविशति। सः चित्रं पश्यति, सन्तुष्टः भवति। सः चित्रं दृष्ट्वा सन्तुष्टः भवति। उत्तमम्। इदानीम् ईदृशवाक्यानाम् अभ्यासं कुर्मः। यथा बालकः विद्यालयं गत्वा पुस्तकं पठित्वा गृहम् आगच्छति।
वाक्ये त्वा द्वयम् अस्ति। तादृशवाक्यं वदन्ति वा? भवान् वदतु। अहं स्नानं कृत्वा पूजां कृत्वा विद्यालयं गच्छामि। उत्तमम्। अहं मन्दिरं गत्वा नमस्कारं कृत्वा गृहम् आगच्छामि। अहं क्रीडित्वा गृहं गत्वा मन्दिरं गच्छामि। शिशुः पतित्वा रोदनं कृत्वा गृहम् आगच्छति। उत्तमम्। अहं फलं खादित्वा जलं पीत्वा फलं खादित्वा जलं पीत्वा शालां गच्छामि। उत्तमम्। अहम् आपणं गत्वा धनं दत्त्वा पुस्तकं स्वीकरोमि। उत्तमम्। माता स्नानं कृत्वा पूजां कृत्वा आहारं स्वीकरोति। सः पठित्वा लिखित्वा शालां गच्छति। भवती वदतु। अहं चित्रमन्दिरं गत्वा चित्रं दृष्ट्वा गृहम् आगच्छामि। उत्तमम्। अहं सङ्गीतं श्रुत्वा ज्ञात्वा सन्तोषम् अनुभवामि। उत्तमम्। अहं प्रश्नं पृष्ट्वा उत्तरं ज्ञात्वा लिखामि। उत्तमम्। इदानीं वयं मिलित्वा एकैकं वाक्यं दीर्घं वदामः। भवान् आरम्भं करोतु। एकं त्वा भवति। अहं गृहं गत्वा स्यूतं स्थापयित्वा क्षीरं पीत्वा गृहपाठं लिखित्वा क्रीडित्वा प्रार्थनां कृत्वा पूजनं करोमि। उत्तमम्। इदानीम् एकं वाक्यं समाप्तम्। पुनः अन्यस्य वाक्यस्य आरम्भं करोति वा? अहम् उद्यानं गत्वा विहारं कृत्वा चलनचित्रं दृष्ट्वा भोजनालयं गत्वा चायं पीत्वा धनं दत्त्वा गृहं गच्छामि। उत्तमम्। उत्तमवाक्यं। भवान् आरम्भं करोतु अन्यस्य वाक्यस्य। अहं देवालयं गत्वा पुष्पम् अर्पयित्वा पूजां कृत्वा नीराजनं कृत्वा देवं नत्वा प्रसादं खादित्वा गृहम् आगच्छामि। उत्तमम्। उत्तमम्। इदानीं बन्धुवाचकशब्दान् जानीमः। रामस्य पिता दशरथः, रामस्य माता कौसल्या। रामस्य पिता दशरथः, रामस्य पिता दशरथः, रामस्य माता कौसल्या। मम पिता गणपतिः, भवतः पिता कः? मम पिता श्रीराम रेड्डी। उत्तमम्। भवतः पिता कः? मम पिता अनिल कुमारः। उत्तमम्। भवत्याः पिता कः? मम पिता शंकरः। उत्तमम्। भवत्याः पिता कः? मम पिता चन्नगंगय्याः। उत्तमम्। भवत्याः माता का? मम माता निर्मला। उत्तमम्। भवत्याः माता का? मम माता उषा। भवतः माता का? मम माता मंगला। उत्तमम्। भवतः माता का? मम माता मंजुला। उत्तमम्। मम माता पार्वती, भवतः माता का? मम माता कलावती। उत्तमम्। उत्तमम्। द्रौपदी द्रुपदराजस्य पुत्री। इदानीं का कस्य पुत्री इति वदन्ति वा? वदतु। सीता जनकस्य पुत्री। उत्तमम्। दाक्षायणी दक्षस्य पुत्री। उत्तमम्। पार्वती पर्वतराजस्य पुत्री। लक्ष्मी समुद्रराजस्य पुत्री। इंदिरा गांधी नेहरू महोदयस्य पुत्री। लवस्य पिता रामः, लवस्य पितामहः दशरथः, लवस्य पितामही कौसल्या, लवस्य पितामही कौसल्या। भवतः पितामहः अस्ति वा? मम पितामहः नास्ति। भवत्याः पितामही अस्ति वा? मम पितामही अस्ति। उत्तमम्। उत्तमम्। पाण्डुमहाराजस्य पुत्रः अर्जुनः, अर्जुनस्य पुत्रः अभिमन्युः, पाण्डुराजस्य पौत्रः अभिमन्युः। ज्ञातं वा?
पाण्डुराजस्य पुत्रः भीमः, भीमस्य पुत्रः घटोत्कजः, पाण्डुराजस्य पौत्रः घटोत्कजः, पुत्रस्य पुत्रः पौत्रः, पुत्रस्य पुत्री पौत्री, लक्ष्मणस्य अग्रजः रामः, भरतस्य अग्रजः लक्ष्मणः, अर्जुनस्य अग्रजः भीमः, भीमस्य अग्रजः युधिष्ठिरः, रामस्य अनुजः लक्ष्मणः, रावणस्य अनुजा शूर्पणखा, दुर्योधनस्य अनुजा दुश्शला। भवतः अग्रजः अस्ति वा? मम अग्रजः अस्ति। अग्रजस्य नाम किम्? मम अग्रजस्य नाम अजयः। भवतः अग्रजः अस्ति वा? मम अग्रजः नास्ति। भवतः अग्रजः अस्ति वा? मम अग्रजः नास्ति। भवत्याः अग्रजः अस्ति वा? मम अग्रजः अस्ति। अग्रजस्य नाम किम्? मम अग्रजस्य नाम गुरुप्रसादः। अग्रजस्य नाम गुरुप्रसादः। मम अग्रजस्य नाम गुरुप्रसादः। भवत्याः अग्रजस्य नाम किम्? मम अग्रजस्य नाम तेजसः। उत्तमम्। युतकं पुरातनयुतकम्, युतकं पुरातनयुतकम्, नूतनयुतकम्, नूतनयुतकम्, पुरातनपुस्तकम्, पुरातनपुस्तकम्, नूतनपुस्तकम्, नूतनपुस्तकम्, पुरातनघटी, पुरातनघटी, नूतनघटी, नूतनघटी। मम गृहे नूतनकार्यानम् अस्ति, मम गृहे नूतनकार्यानम् अस्ति। भवतः गृहे किं नूतनम् अस्ति? मम गृहे नूतनं दूरदर्शनम् अस्ति। उत्तमम्। मम गृहे नूतन दूरवाणी अस्ति। उत्तमम्। मम गृहे नूतनं सङ्गणकम् अस्ति। उत्तमम्। मम गृहं नूतनम्। उत्तमम्। मम कङ्कणं नूतनम् अस्ति। उत्तमम्। मम घटी नूतना अस्ति। उत्तमम्। एषा मम नूतनसखी। उत्तमम्, उत्तमम्। मम घटी पुरातनघटी, मम घटी पुरातनघटी। मम घटी अपि पुरातनघटी। भवत्याः घटी अपि पुरातनघटी। मम गृहं पुरातनगृहम्। उत्तमम्। एतत् पुरातनकरवस्त्रम्। एषा पुरातनलेखनी। भवतः लेखनी नूतनलेखनी वा पुरातनलेखनी वा? मम लेखनी नूतनलेखनी। भवत्याः हारः नूतनहारः वा? मम हारः नूतनहारः। उत्तमम्। भवत्याः वस्त्रं नूतनवस्त्रं वा? आम्, मम वस्त्रं नूतनवस्त्रम्। भवत्याः घटी नूतनघटी वा पुरातनघटी वा? मम घटी नूतनघटी। उत्तमम्। पुरातनं नूतनम्। चषके किञ्चित् जलम् अस्ति, चषके किञ्चित् जलम् अस्ति, कूप्यां बहु जलम् अस्ति, कूप्यां बहु जलम् अस्ति, अहं किञ्चित् जलं पिबामि। जलम् इच्छति वा? इच्छति। किञ्चित् भवती किञ्चित् जलं पिबति वा बहु जलं पिबति वा? किञ्चित् जलं पिबामि। उत्तमम्। सः किञ्चित् जलं पिबति वा बहु जलं पिबति वा? किञ्चित् जलं। उत्तमम्। अहं बहु अन्नं खादामि। एषा बहु क्रीडति। अद्य गृहपाठः अस्ति। अहं बहु वदामि।
अहम् बहु खादामि किञ्चित् कार्यं करोमि। अहम् बहु लिखामि किञ्चित् खादामि। अहम् बहु लिखामि किञ्चित् वदामि। समुद्रे बहु जलमस्ति। नद्यां बहु जलमस्ति। नगरे बहु जनाः सन्ति। मम गृहे बहु जनाः सन्ति। मम कोशे बहु धनम् अस्ति। एषः दण्डः ह्रस्वः अस्ति। एषः दण्डः दीर्घः अस्ति। ह्रस्वः अस्ति, दीर्घः अस्ति। रज्जुः ह्रस्वा अस्ति। रज्जुः ह्रस्वा अस्ति। रज्जुः दीर्घा अस्ति। एषा रज्जुः ह्रस्वा अस्ति। एषा रज्जुः दीर्घा अस्ति। एतस्याः वेणी दीर्घा अस्ति। एतस्याः वेणी ह्रस्वा अस्ति। एतस्याः वेणी दीर्घा अस्ति। एतस्याः वेणी ह्रस्वा अस्ति। कस्याः वेणी दीर्घा अस्ति? मम वेणी दीर्घा अस्ति। कस्याः नासिका दीर्घा अस्ति? एतस्याः नासिका दीर्घा अस्ति। किं किं दीर्घमस्ति? गंगा नदी दीर्घा अस्ति। महात्मा गांधीजी मार्गः दीर्घः अस्ति। उत्तमम्। दण्डदीपं दीर्घः अस्ति। दण्डदीपः दीर्घः अस्ति। दण्डदीपः दीर्घः अस्ति। सर्पः दीर्घः अस्ति। सर्पः दीर्घः अस्ति। सर्पः दीर्घः अस्ति। गजस्य शुण्डः दीर्घः अस्ति। गजस्य शुण्डः दीर्घः अस्ति। गजस्य शुण्डा दीर्घा अस्ति। शारदायाः शाटिका दीर्घा अस्ति। रामायणकथा दीर्घा अस्ति। अहं दीर्घं वाक्यं वदामि। उत्तमम्, उत्तमम्। स्थूलः अस्ति, स्थूलः अस्ति। कृशः अस्ति, कृशः अस्ति। अत्र कः स्थूलः अस्ति? भवान् स्थूलः अस्ति। गजः स्थूलः अस्ति। मम सखी स्थूला अस्ति। मम पिता कृशः अस्ति। मम अनुजा कृशा अस्ति। उत्तमम्। गणेशस्य उदरं स्थूलम् अस्ति। गणेशस्य उदरं स्थूलम् अस्ति। भीमः कथम् अस्ति? भीमः स्थूलः अस्ति। बकासुरः? बकासुरः स्थूलः अस्ति। घटोत्कचः? घटोत्कचः स्थूलः अस्ति। कुम्भकर्णः? कुम्भकर्णः स्थूलः अस्ति। उत्तिष्ठतु। भवतः नाम किम्? मम नाम अरुणः। हस्तम् उपरि करोतु। अरुणस्य हस्तः कृशः अस्ति। अरुणस्य हस्तः कृशः अस्ति। अरुणस्य हस्तः कथम् अस्ति? मम हस्तः स्थूलः अस्ति। मम हस्तः स्थूलः अस्ति। अहम् इदानीम् एकां कथां वदामि। पुरातनकाले एकः महाराजः आसीत्। सः चित्रकलां बहु प्रीणाति स्म। विशेषतः प्राकृतिकचित्रं तस्य बहु इष्टम्। एकदा सः चित्रं लेखितुं पर्वतस्य आरोहणं करोति। पर्वतस्य उपरि उपविशति। परितः सुन्दरप्राकृतिकदृश्यं। तस्य सन्तोषः भवति। सः लेखनसामग्रीः स्वीकरोति। सर्वं सम्यक् स्थापयति। चित्रलेखनस्य आरम्भं करोति। बहु सुन्दरतया चित्रं भवति। इतोपि वर्णः यत्र आवश्यकः तत्र सर्वत्र वर्णं लेपयति।
महाराजस्य संतोषः भवति। परंतु दूरतः कथं दृश्यते चित्रं इति द्रष्टुं पृष्ठतः गच्छति। महाराजः एकं पदं पदद्वयं त्रीणि पदानि इति पृष्ठतः पृष्ठतः गच्छति। महाराजः चित्रमेव पश्यन् अस्ति, बहु सुंदर दृश्यं, आनंदः भवति, इतोपि पृष्ठतः गच्छामि इति चिन्तयति। इतोपि पदद्वयं गच्छति, पश्यति सुंदरं दृश्यते, इतोपि पृष्ठतः गच्छति। परंतु पृष्ठतः किञ्चित् दूरे एव एकः महान् खातः अस्ति, महान् खातः। यदि महाराजः पदद्वयं स्थापयति महाराजः पतति। परंतु तत्र एकः मेषपालः आगच्छति, सः पश्यति, अरे महाराजः पृष्ठतः पृष्ठतः गच्छति, तत्र महान् खातः अस्ति, इतः परं महाराजः पतिष्यति, अहं किमपि करोमि इति मेषपालकः चिन्तयति। किं करोमि? तदा तस्य प्रत्युत्पन्न मतित्वं कार्यं करोति। तस्य हस्ते दण्डः अस्ति, सः मेषपालकः दण्डं गृहीत्वा सम्यक् क्षिपति, चित्रस्य उपरि एव क्षिपति, चित्रं भग्नं भवति। महाराजस्य कोपः आगच्छति, मया बहु सुंदर चित्रं लिखितं, बहु प्रयत्नं कृत्वा लिखितवान्, परंतु एषः दुष्टः मेषपालः मम सुंदर चित्रं नाशितवान्, तं मारयामि इति कोपेन मेषपालं पश्यति। मेषपालः भीत भीत इव समीपे आगच्छति, तस्य भयं, महाराजस्य कोपः, इदानीं मां मारयति इति चिन्तयति। परंतु तस्य अंतरंगे एकं धैर्यमस्ति, महाराज भवान सुंदर चित्रं लिखितवान्, परंतु भवतः पृष्ठतः एव महान् खातः अस्ति, परंतु भवान न दृष्टवान्, यदि एकं पदं पृष्ठतः स्थापयति भवान महति खाते पतति, भवान मृतः भविष्यति, तादृश प्रसंगे मया किं करणीयम्? अहं चिन्तितवान्, दण्डं स्वीकृत्य चित्रं ताडितवान्, चित्रं नष्टं भवतु नाम, परंतु अस्माकं महाराजः जीवतु, यदि महाराजः जीवति सुंदर चित्राणि बहूनि लेखितुं शक्नोति, यदि महाराजः न भवति अस्माकं सर्वेषां महत् दुःखं भवति, महाराजस्य जीवरक्षणं अस्माकं महत् कर्तव्यं, तदर्थं अहं दण्डेन चित्रं ताडितवान्, यदि दोषः अस्ति क्षाम्यतु भोः। मेषपालस्य वचनं श्रुत्वा महाराजस्य महान् सन्तोषः भवति, सः चिन्तयति भगवान् एव एतं मेषपालं प्रेषितवान्, मम जीवरक्षणार्थं मेषपालं भगवान् एव प्रेषितवान् इति सन्तोषम् अनुभवति। मेषपालं गृह्णाति, मेषपाल भवान् सामान्यः न, अद्भुतकार्यं कृतवान्, मम जीवरक्षणं कृतवान्, मम महान् आनन्दः जातः, भवते अहं पुरस्कारं ददामि इति तस्य पुरस्कारं करोति। मेषपालस्य वचनं श्रुत्वा महाराजस्य महान् आनन्दः अभवत्, सः मेषपालं अभिनन्दितवान्, स्व आस्थानं नीतवान्, बालकस्य पितरमपि आहूतवान्, बालकं पितरञ्च सत्कृतवान्, तयोः प्रोत्साहनं दत्तवान्, बालकं विद्याभ्यासार्थं प्रेरितवान्, अग्रे बालकः उत्तम विद्वान् भवति, स एव बालकः अग्रे महाराजस्य आस्थाने सचिवः अपि भविष्यति। कथायाः अर्थं ज्ञातवन्तः वा? धन्यवादः। नमो नमः। नमो नमः। नमो नमः। संस्कृतभाषाशिक्षणे भवतां हार्दं स्वागतम्। पूर्वतनपाठे पुरातनं, नूतनं, बहु, किञ्चित्, दीर्घः, ह्रस्वः इत्यादि शब्दान् ज्ञातवन्तः। तेषां बिन्दूनां पुनः स्मारणं किञ्चित् कुर्मः। भीमः बहु खादति, अहं
किंचित कार्यं करोमि बहु खादामि किंचित कार्यं करोमि गंगा नदी दीर्घा अस्ति रंग्राव मार्गः ह्रस्वः अस्ति मम घटी पुरातन घटी मम युतकं नूतन युतकं भवन्तः वदन्ति वा भवती वदतु मम वस्त्रं नूतन वस्त्रं मम घटी नूतन घटी मम घटी नूतन घटी मम घटी नूतन घटी मम वेणी ह्रस्वा वेणी उत्तमं मम उपनेत्रं पुरातन उपनेत्रं नवदेहल्यां मार्गः दीर्घः अस्ति मम वेणी दीर्घः अस्ति मम वेणी दीर्घा अस्ति मम वेणी दीर्घा अस्ति मम उत्तरीयं दीर्घः अस्ति मम उत्तरीयं दीर्घम् अस्ति मम उत्तरीयं दीर्घम् अस्ति मम स्यूतः पुरातनस्यूतः सः बहु खादति अहं किञ्चित् जानामि अहं किञ्चित् जानामि अहं बहु जानामि किञ्चित् वदामि उत्तमम् अहं बहु मोदकं खादामि देहलीनगरे पुरातनभवनम् अस्ति मम पाठशालां नूतनं पाठशालां मम पाठशाला नूतन पाठशाला एषः वृक्षः उन्नतः अस्ति एषः वृक्षः उन्नतः अस्ति एषः वृक्षः वामनः अस्ति वृक्षः कथम् अस्ति वृक्षः उन्नतः अस्ति वृक्षः कथम् अस्ति वृक्षः वामनः अस्ति पुरुषः कथम् अस्ति पुरुषः कथम् अस्ति पुरुषः वामनः अस्ति अभिजितः उन्नतः अस्ति सूरजः वामनः अस्ति कः उन्नतः अस्ति अभिजितः उन्नतः अस्ति कः वामनः अस्ति सूरजः वामनः अस्ति इदानीं वर्णवाचकानां परिचयं सम्पादयामः शुकः शुकस्य वर्णः हरितः शुकस्य वर्णः कः शुकस्य वर्णः हरितः पर्णम् पर्णस्य वर्णः कः पर्णस्य वर्णः हरितः पुष्पस्य वर्णः पीतः पुष्पस्य वर्णः कः पुष्पस्य वर्णः पीतः सेमन्ती पुष्पस्य वर्णः कः सेमन्ती पुष्पस्य वर्णः पीतः काकस्य वर्णः कृष्णः काकस्य वर्णः कः काकस्य वर्णः कृष्णः कृष्णफलकस्य वर्णः कः कृष्णफलकस्य वर्णः कृष्णः पत्रस्य वर्णः श्वेतः पत्रस्य वर्णः कः पत्रस्य वर्णः श्वेतः दन्तस्य वर्णः कः दन्तस्य वर्णः श्वेतः क्षीरस्य वर्णः कः क्षीरस्य वर्णः श्वेतः आसन्दस्य वर्णः रक्तः आसन्दस्य वर्णः कः आसन्दस्य वर्णः रक्तः स्वादुफलस्य वर्णः कः स्वादुफलस्य वर्णः रक्तः अन्तः रक्तम् अस्ति रक्तस्य वर्णः कः रक्तस्य वर्णः रक्तः उत्तिष्ठतु वस्त्रस्य वर्णः नीलः वस्त्रस्य वर्णः कः वस्त्रस्य वर्णः नीलः
भित्तेः वर्णः कः भित्तेः वर्णः नीलः आकाशस्य वर्णः कः आकाशस्य वर्णः नीलः उत्तमम् राष्ट्रध्वजः राष्ट्रध्वजे त्रयः वर्णाः सन्ति कः वर्णः हरितः वर्णः कः वर्णः श्वेतः वर्णः काषायः वर्णः कः वर्णः काषायः वर्णः चक्रम् अस्ति चक्रस्य वर्णः कः चक्रस्य वर्णः नीलः कः कः वर्णः अस्ति हरितः श्वेतः काषायः नीलः ओ चक्रस्य वर्णः कः चक्रस्य वर्णः नीलः राष्ट्रध्वजे कः कः वर्णः अस्ति राष्ट्रध्वजे हरितः श्वेतः काषायः नीलः वर्णः अस्ति उत्तमम् कस्य कः वर्णः इति इदानीं वदन्तु मेघस्य वर्णः नीलः उत्तमम् कर्णस्य वर्णः हरितः उत्तमम् केशस्य वर्णः कृष्णः उत्तमम् हंसस्य वर्णः श्वेतः नीलकण्ठस्य कण्ठः नीलः क्षीरस्य वर्णः श्वेतः श्रीकृष्णस्य वर्णः नीलः अहम् ईदृशफलम् इच्छामि तादृशफलं न इच्छामि मम समीपे ईदृशघटी अस्ति हस्तम् उपरि करोतु तादृशघटी नास्ति मम समीपे तादृशघटी नास्ति भवत्याः समीपे कीदृशघटी अस्ति मम समीपे ईदृशघटी अस्ति भवतः समीपे ईदृशघटी अस्ति वा अस्ति मम समीपे तादृशघटी नास्ति उत्तमम् मम गृहे ईदृशकपिः अस्ति कस्यापि गृहे ईदृशकपिः अस्ति वा मम गृहे अपि तादृशकपिः अस्ति भवत्याः गृहस्य कपिः ईदृशशब्दं करोति वा मम भवत्याः गृहस्य कपिः ईदृशशब्दं करोति वा तादृशशब्दं करोति ओ महामर्कटः इदानीम् अहं वस्तु प्रदर्श्य भिन्नभिन्ननाम वदामि तादृशवस्तु भवतां गृहे अस्ति वा नास्ति वा इति वदन्तु दण्डः मम गृहे तादृशदण्डः नास्ति उत्तमम् अस्ति वा नास्ति वा नास्ति पुनः वदतु मम गृहे तादृशदण्डः नास्ति घटी मम गृहे अपि तादृश घटी अस्ति चषकः मम गृहे अपि तादृशचषकः अस्ति लेखनी मम गृहे तादृशलेखनी अस्ति पाञ्चालिका मम गृहे तादृशपाञ्चालिका नास्ति आसन्दः मम गृहे तादृश आसन्दः अस्ति उत्तमम् कपिः मम गृहे तादृशकपिः नास्ति कृष्णफलकम् मम गृहे तादृशकृष्णफलकः नास्ति युतकम् मम समीपे तादृशयुतकं नास्ति करवस्त्रम् मम समीपे तस्य करवस्त्रं नास्ति ईदृशकरवस्त्रम् अस्ति वा मम समीपे तादृशकरवस्त्रं नास्ति उत्तमम् उत्तमम् भवतः समीपे कीदृशवस्त्रम् अस्ति मम समीपे कीदृशवस्त्रम् अस्ति कीदृशवस्त्रम् अस्ति ईदृशवस्त्रम् अस्ति मम समीपे ईदृशवस्त्रम् अस्ति मम समीपे ईदृशवस्त्रम् अस्ति मम समीपे ईदृशघटी अस्ति मम समीपे ईदृशघटी अस्ति मम समीपे ईदृशयुतकम् अस्ति मम समीपे ईदृश उत्तरीयम् अस्ति उत्तमम् मम समीपे ईदृशं वस्त्रम् अस्ति उत्तमम् मम समीपे ईदृश उपनेत्रम् अस्ति ईदृशकङ्कणं कस्यापि समीपे नास्ति
मम समीपे ईदृशकं कलम अस्ति ईदृशपत्रं कुत्र लभ्यते तादृशपत्रं अक्षरे लभ्यते मम समीपे ईदृशकरवस्त्रम् अस्ति ईदृशवस्त्रं कस्यापि समीपं नास्ति ईदृशकर्णकुण्डलम् अस्याः समीपे नास्ति कस्यापि समीपे नास्ति पुनः वदतु ईदृशकर्णकुण्डलं कस्याः समीपे नास्ति कस्याः अपि समीपे नास्ति पुनः वदतु ईदृशकर्णकुण्डलं कस्याः अपि नास्ति कस्यापि समीपे नास्ति मम समीपे ईदृश युतकम् अस्ति उत्तमम् ईदृश तादृश कीदृश इदानीम् एकं नूतनम् अंशं जानीमः सन्दीपः क्रीडाङ्गणं गच्छति क्रीडति सन्दीपः क्रीडितुं क्रीडाङ्गणं गच्छति सन्दीपः क्रीडितुं क्रीडाङ्गणं गच्छति सन्दीपः किमर्थं क्रीडाङ्गणं गच्छति सन्दीपः क्रीडितुं क्रीडाङ्गणं गच्छति उत्तमं बालकः विद्यालयं गच्छति पठति बालकः पठितुं विद्यालयं गच्छति बालकः किमर्थं विद्यालयं गच्छति बालकः पठितुं विद्यालयं गच्छति उत्तमं पठति पठितुं क्रीडति क्रीडितुं खादति खादितुं जानाति ज्ञातुं वदति वक्तुं पिबति पातुं पिबति पातुं पिबति पातुं गच्छति गन्तुं आगच्छति आगन्तुं उत्तिष्ठति उत्थातुं उत्थातुं उत्तिष्ठति उत्थातुं उपविशति उपातुं उपवेष्टुं उपविशति उपवेष्टुं जानाति ज्ञातुं करोति कर्तुं कर्तुं करोति कर्तुं शृणोति श्रोतुं शृणोति श्रोतुं वदति वक्तुं शृणोति श्रोतुं खादति खादितुं खादति खादितुं ददाति दातुं दातुं ददाति दातुं पश्यति द्रष्टुं पश्यति द्रष्टुं इदानीं अन्यविध अभ्यासं कुर्मः अहम् एकं वाक्यं वदामि यथा बालकः विद्यालयं गच्छति भवन्तः बालकः विद्यालयं गन्तुम् इच्छति इति वदन्तु ज्ञातं वा ज्ञातम् रमेशः क्रिकेट् क्रीडति रमेशः क्रिकेट् क्रीडितुम् इच्छति राघवः पठति राघवः पठितुम् इच्छति मुकेशः वदति मुकेशः वक्तुम् इच्छति लता क्रीडति लता क्रीडितुम् इच्छति वेङ्कटेशः चालयति वेङ्कटेशः चालयितुम् इच्छति महेशः चलनचित्रं पश्यति महेशः चलनचित्रं द्रष्टुम् इच्छति षण्मुखः गृहे वासं करोति षण्मुखः गृहे वासं कर्तुम् इच्छति षण्मुखः गृहे वासं कर्तुम् इच्छति वासुदेवः देहलीं गच्छति वासुदेवः देहलीं गन्तुम् इच्छति
महिला आभरणं धरति महिला आभरणं धरितुम इच्छति धर्तुम इच्छति महिला आभरणं धर्तुम इच्छति पुरुषः शक्तिं प्रदर्शयति पुरुषः शक्तिं प्रदर्शयितुम इच्छति पंडितः कथां वदति पंडितः कथां वक्तुम इच्छति वक्तुम इच्छति पंडितः कथा पंडितः कथा वक्तुम इच्छति गायकः गीतं गायति गायकः गानं गातुम इच्छति अहम् इदानीं एकां कथां वदामि एकः ग्रामः ग्रामे एकः सत्पुरुषः सः बहु सज्जनः सः जीवनार्थं धनस्य संग्रहं न कृतवान् भिक्षाटनवृत्त्या जीवनं करोति स्म भिक्षाटनं करोति जीवनं करोति धनसंग्रहं न करोति प्रतिदिनं तपः करोति प्रातःकाले मध्याह्ने रात्रौ एवं तदा तदा तपः करोति मनसः संस्कारः भवति तत्कारणतः तस्य मनः शुद्धं सात्विकं अस्ति एका शक्तिः आगता तपसः प्रभावेण तस्य मनसः एका शक्तिः आगता का सा शक्तिः अन्यस्याः मनसि अथवा अन्यस्य मनसि यः भावः भवति तं भावं सः सज्जनः ज्ञातुं शक्नोति सः सत्पुरुषः तपसः प्रभावेण एव तत्सर्वं ज्ञातुं शक्नोति स्म एकदा सः अन्यं ग्रामं गच्छति सः ग्रामः दूरे अस्ति मार्गे आयासः भवति समीपे एकं कुटीरं पश्यति तत्र गच्छति स्वामिनं पृच्छति कृपया किञ्चित् जलं ददातु यजमानः आगच्छति जलं ददाति यदा किञ्चित् पिबति तस्य मनसि किमपि भवति सः चिन्तयति जलं पर्याप्तं गच्छामि इति त्वरां करोति तदा गृहस्य स्वामी वदति भोः न गच्छतु किञ्चित् क्षीरं ददामि क्षीरं स्वीकरोतु परन्तु एषः सज्जनः वदति नैव अहं गच्छामि परन्तु गृहस्वामी बहु आग्रहं करोति अन्तः गच्छति क्षीरमानयति बहु आग्रहकारणतः सः सज्जनः तिष्ठति क्षीरं गृह्णाति सज्जनः स्वीकृतवान् आग्रहकारणतः परन्तु हस्तेन किञ्चिदेव क्षीरं पीतवान् तदा एव तस्य मनसि एकविधस्पन्दनम् अभवत् सः गृहस्वामिनं पृष्टवान् भवतः गृहे धेनुः अस्ति वा गृहस्वामी वदति आम् अस्ति पुनः सत्पुरुषः पृच्छति एकवारं द्रष्टुमिच्छामि अस्तु आगच्छतु इति सत्पुरुषं गृहस्वामी नयति सत्पुरुषः धेनुं पश्यति धेनोः कण्ठे बन्धनमस्ति बन्धनमपि पश्यति धेनोः बहिर्गमनमार्गमपि पश्यति तदा गृहस्वामी पृच्छति किमर्थं भवान् तथा पश्यति तदा किमपि नास्ति इति सत्पुरुषः वदति तदा पुनः एषः गृहस्वामी आग्रहं करोति वदतु वदतु अस्तु इति सत्यं वदति एषा धेनुः भवदीया धेनुः न कुतश्चित् चोरिता धेनुः सत्यं वा न वा तदा गृहस्वामिनः मुखं म्लानं भवति सत्यं परन्तु भवान् कथं ज्ञातवान् इति पृच्छति तदा एषः वदति सत्पुरुषः भोः गृहस्वामिन् भवान् क्षीरं दत्तवान् तदा मम मनसि विकारः समुत्पन्नः मम मनसि अपि अहं चोरयामि इति भावः उत्पन्नः
तदर्थम अहम गोष्ठं गत्वा सर्वं दृष्टवान्। परंतु यदा चौर्यं करणीयमेव इति महती इच्छा अभवत् अहम गन्तुं त्वरां कृतवान्। एवं आहारस्य प्रभावः मनसः उपरि भवति। चोरः यदि आहारं ददाति मनुष्यस्य अपि चौर्यबुद्धिः भवति। एवमेव एतस्मिन् संदर्भे अभवत्। अहम चिंतितवान् एषा धेनुः चोरिता धेनुः, तदर्थं मम मनसि अपि चौर्यं करणीयम् इति बुद्धिः उत्पन्ना। सत्यं वा न वा, एषा धेनुः चोरिता वा न वा? तदा गृहस्वामी स्वात्मनः दोषं अंगीकरोति। सत्यं, इतः परं अहम् एतां धेनुं मम गृहे न स्थापयामि, एतस्य यजमानाय प्रत्यर्पयामि इति वदति, प्रत्यर्पयति च। कथायाः अर्थः ज्ञातः किल? ज्ञातः। धन्यवादः। नमो नमः। नमो नमः।